ब्रह्मबोधः परानन्दः पारिजातापहारकः पौण्ड्रकप्राणहरणः काशीराजनिषूदनः कृत्यागर्वप्रशमनो विचक्रपददीक्षितः हंसविध्वंसनः साम्बजनकोडिम्बकार्दनः मुनिर्गोप्ता पितृवरप्रदः सवणदीक्षितः रथीसारथ्य निर्देष्टा फाल्गुनः फाल्गुनप्रियः सप्ताब्धिस्तम्भनोद्भातो हरिः सप्ताब्धिभेदनः आत्मप्रकाशः पूर्णः श्रीरादिनारायणेक्षितः विप्रपुत्रप्रदश्चैव सर्वमातृसुतप्रदः पार्थविस्मयकृत्पार्थप्रणवार्थप्रबोधनः कैलासयात्रा सुमुखो बदर्याश्रमभूषणः घण्टाकर्णक्रियामौढ्यात्तोषितो भक्तवत्सलः मुनिवृन्दादिविध्येयो घण्टाकर्णवरप्रदः तपश्चर्यापरश्चीरवासाः पिङ्गजटाधरः प्रत्यक्षीकृतभूतेशः शिवस्तोता शिवस्तुतः कृष्णा स्वयंवरालोककौतुकी सर्वसम्मतः बलसंरम्भशमनो बलदर्शितपाण्डवः यतिवेशार्जुनाभीष्टदायी सर्वात्मगोचरः सुभद्रा पाल्गुनोद्वाहकर्ता प्रीणितपाल्गुनः खाण्डवप्रीणिताच्युष्मान्मयदानवमोचनः सुलभो राजसूयार्घयुधिष्ठिरनियोजकः भीमादिदधरासन्धो मागधात्मजराज्यतः राजबन्धननिर्मोक्ता राजसूयाग्रपूजनः चैत्याद्यसहनो भीष्मस्तुतः सात्वतपूर्वजः सर्वात्मार्थसमाहर्ता मन्दराचलधारकः यज्ञावतारः प्रह्लादप्रतिज्ञाप्रतिपालकः बलियज्ञसभाध्वंसी दृप्तक्षत्रकुलान्तकः दशग्रीवान्तको जेता रेवती प्रेमवल्लभः सर्वावताराधिष्ठाता वेदवाक्यविमोहनः कलिदोषनिराकर्ता दशनामादृढव्रतः अमेयात्मा जगत्स्वामी वाग्मी चैत्यशिरोहरः द्रौपदीरचितस्तोत्रः केशवः पुरुषोत्तमः नारायणो मधुपतिर्माधवो दोषवर्जितः गोविन्दः पुण्डरीकाक्षो विष्णुश्च मधुसूदनः त्रिविक्रमस्त्रिलोकेशो वामनः श्रीधरः पुमान् ऋषिकेशो वासुदेवः पद्मनाभो महाकृतः दामोदरश्चतुर्व्यूहः पाञ्चालिमानरक्षणः साल्वघ्नः समरश्लाघी दन्तवक्रनिबर्हणः दामोदरप्रियसखा पितृकास्वादनप्रियः घृणीदामोदरः श्रीदो गोपी पुनरवेक्षकः गोपिकामुक्तिदो योगी दुर्वासस्तृप्तिकारकः अभिज्ञातव्रजाकीर्णपाण्डवालोकनोजयी पार्थसारथ्य निरतः प्राज्ञः पाण्डवदूत्यकृत् विदुरादित्यसन्तुष्टः कुन्ती सन्तोषदायकः सुयोधनस्तिरस्कर्ता दुर्योधनविकारवित् विदुराभिष्टुतो नित्यो वाष्णेयो मङ्गलात्मकः पञ्चविंशतितत्त्वेशश्चतुर्विंशतिदेहभाक् सर्वानुग्राहकः सर्वदाशार्गः सततार्चितः अचिन्त्यो मधुरालापः साधुदर्शी दुरासदः मनुष्यधर्मानुगतः कौरवेन्द्रक्षयेक्षितः उपेन्द्रो दानवारातिरुरुगीतो महाद्युतिः ब्रह्मण्यदेवः श्रुतिमान् गोब्राह्मणगिताशयः वरशीलशिवारम्भः सुविज्ञानविमूर्तिमान् स्वभावशुद्धः सन्मित्रः सुशरण्यः सुलक्षणः।